चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षु कोदण्ड पद्ममालालषत्करा। दृष्ट्वा तां मुमुहुर्देवाः प्रेणुमुर्विगतज्वराः तुष्टुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं पराम्। श्रीदेवाः ऊचुः जय लक्ष्मी जगन्मातः जय लक्ष्मी परात्परे जय कल्याण निलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणी शान्ते जय श्री ललिते रमे जय श्री विजये देवीश्वरी श्रीदे जयर्धिदे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्जो पादपङ्कजशोभिते कणोरणुतरे लक्ष्मी महतोऽपि महीयसी। अतरं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कटिस्ते च कुक्षिस्ते पृथिवी मता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरो मतम् दृशश्चन्द्रार्कदहना दिशः कर्णभुजः सुराः। मरुतस्तु तवोच्छ्वासा वाचस्ते श्रुतयो मताः क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यरूपाणि रूपाणि भुवनानि ते। शिरोरुहा गणास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसना ते सरस्वती महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ग निखिलाः प्रजाः हृतस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। इदानीं दृश्यसि ब्राह्मी नारायणी प्रियशङ्करी नमस्तस्यै महालक्ष्मी गजमुख्यै नमो नमः। सर्वशक्त्यै सर्वदात्रै महालक्ष्म्यै नमो नमः। या ससर्ज विराज च ततोजं विष्णुमीश्वरम्। हृदं तथा सुराग्रयाश्च तस्यै लक्ष्म्यै नमो नमः। त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः। यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः। वाग्विभूत्यै गुरुतन्व्यै महालक्ष्म्यै नमो नमः। कम्भरायै सर्वविद्यावरायै ते नमो नमः। जया ललिता पाञ्चाली रमातन्वै नमो नमः। पद्मावती रमाहंसी सुगुणाज्ञा श्रियै नमः। नमः सुतापसन्नैवं छन्दयामास सद्वरैः। फलश्रुति श्रीलक्ष्मी उवाच स्तावका मे भविष्यन्ति श्रीयशो धर्म संवृताः विद्या विनय सम्पन्ना निरोगा दीर्घजीविनः। पुत्र मित्र कलत्राढ्या भविष्यन्ति सुसम्पदाः पठनात् श्रवणादस्य शत्रुभीतिर्विनश्यति। राजभीतिः कदनानि विनश्यति न संशयः। भुक्तिं मुक्तिं भाग्यमृद्धिम् उत्तमां च लभेन्नरः। श्रीलक्ष्मीनारायण संहितायां देवसंकृता श्रीमहालक्ष्मी ललिता स्तोत्रं सम्पूर्णम्।